श्रीमद्व्योमपुरीशाय भूदेव्यागृहमेधिने पुत्रपौत्रादिपूर्णाय ब्रह्माद्यैरस्तु मङ्गलम्। श्रीमद्व्योमपुरीशाय भूदेव्यागृहमेधिने पुत्रपौत्रादिपूर्णाय ब्रह्माद्यैरस्तु मङ्गलम्। मार्कण्डेयर्षिमान्याय खण्डितामरशत्रवे पुण्डरीकदलाक्षाय महीनाथाय मङ्गलम्। शठवैरिकलिध्वंसिः सरोवेतालसूरिभिः नित्यस्तुतपदाब्जाय धरणीशाय मङ्गलम्। वेदान्तदेशिकमुखैराचार्यैरर्चिताङ्घ्रये आकाशनगरीशाय वसुधेशाय मङ्गलम्। हेममुक्तामणिव्योमपुरीशा मत्पतिस्तथा इति पञ्चावताराय निस्तुलेशाय मङ्गलम्। घटयित्रे दुर्घटानाम् समाहर्त्रे च सम्पदाम् विनिहन्त्रे च विपदाम् महीभर्त्रेस्तु मङ्गलम्। लावण्यनिधये पास्तलवणाय महीकृते कारुण्येनावतीर्णाय शरण्यायास्तु मङ्गलम्। शुद्धानन्दविमानेऽस्मिन् स्वयं व्यक्ताय तेजसे अहोरात्रसरस्तीर पारिजाताय मङ्गलम्। मार्कण्डेयस्य तार्क्ष्यस्य धर्मसह्यजयोरपि प्रत्यक्षायाम्बुजाक्षाय धरानाथाय मङ्गलम्। भूमिदेवी समेतस्य श्रीनिवासस्य भक्तितः मङ्गलाशासनमिदम् पठतामस्तु मङ्गलम्। मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। यावदावर्तते चक्रम् यावती च वसुन्धरा तावत्त्वमिह सर्वस्य स्वामित्वमनुवर्तय। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। तपस्ये फाल्गुने मासे एकादश्याम् तिथौ मुने पुण्ये श्रवणनक्षत्रे मुहूर्तेऽभिजिदाह्वये आजगाम महायोगी साक्षान्नारायणो हरिः सदेव श्रीनिवासाख्यो भूमिदेव्याः पतिर्विभुः। वसुन्धरा विवाहार्थम् लोकानुग्रहकाम्यया श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीमद्व्योमपुरीशाय श्रीनिवासाय मङ्गलम्। श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीमद्व्योमपुरीशाय श्रीनिवासाय मङ्गलम्।